नमः सर्वेभ्यः। अद्य भरतमुनेः नाट्यशास्त्रस्य ताण्डवलक्षणं नाम्नि चतुर्थो अध्यायः शृणुमः। एवं तु पूजनं कृत्वा मया प्रोक्ताः पितामहः आज्ञापय प्रभो क्षिप्रं कः प्रयोगः प्रयुज्यताम्। तदोऽस्म्युक्तो भगवता योजयामृतमन्थनम् एतदुत्साहजननं सुरप्रीतिकरं तथा योऽयं समवकारस्तु धर्मकामार्थसाधकः मया प्राग्रथितो विद्वन् सप्रयोगः प्रयुज्यताम्। तस्मिन् समवकारे तु प्रयुक्ते देवदानवाः हृष्टाः समभवन् सर्वे कर्मभावानुदर्शनात्। कस्यचित्त्वथ कालस्य मामाहाम्बुजसम्भवः नाट्यं सन्दर्शयामोऽद्य त्रिनेत्राय महात्मने। ततः सार्धं सुरैर्गत्वा वृषभाङ्गनिवेशनं समभ्यर्च्य शिवं पश्चात् उवाचेदं पितामहः मया समवकारस्तु योऽयं सृष्टः सुरोत्तम श्रवणे दर्शने चास्य प्रसादं कर्तुमर्हसि। पश्याम इति देवेषु द्रुहिणं वाक्यमब्रवीत्। ततो मामाह भगवन् सज्जो भव महामते। ततो हिमवतः पृष्टे नानानगसमाकुले बहुभूतगणाकीर्णे रम्यकन्दरनर्जरे पूर्वरङ्गः कृतः पूर्वं तत्रायं द्विजसत्तमाः तथा त्रिपुरदाहश्च डिमसज्ञः प्रयोजितः। ततो भूतगणाः हृष्टाः कर्मभावानुकीर्तनात् महादेवश्च सुप्रीतः पितामहमथाब्रवीत् अहो नाट्यमिदं सम्यक् त्वया सृष्टं महामते। यशस्यं च शुभार्थं च पुण्यं बुद्धिविवर्धनं मयापीदं स्मृतं नृत्तं सन्ध्याकालेषु नृत्यता नानाकरणसंयुक्तैरङ्गहारैर्विभूषितं पूर्वरङ्गविधावस्मिन् त्वया सम्यक् प्रयुज्यताम्। महागीतेषु चैवार्थान् सम्यगेवाभिनेष्यसि। यश्चायं पूर्वरङ्गस्तु त्वया शुद्धः प्रयोजितः एभिर्विमिश्रितश्चायं चित्रो नाम भविष्यति। श्रुत्वा महेश्वरवचः प्रत्युक्तं च स्वयंभुवा प्रयोगमङ्गहाराणाम् आचक्ष्व सुरसत्तमा। ततस्तण्डुं समाहूय प्रोक्तवान् भुवनेश्वरः प्रयोगमङ्गहाराणाम् आचक्ष्व भरताय वै। ततो ये तण्डुना प्रोक्ता अङ्गहारा महात्मना नानाकरणसंयुक्तान् व्याख्यास्यामि सरेचकान्। स्थिरहस्तोऽङ्गहारस्तु तथा पद्यस्तकः स्मृतः सूजीविद्धस्तथा चैव ह्यपविद्धस्तथैव च आक्षिप्तिकोऽथ विज्ञेयस्तथा चोल्खट्टितस्मृतः विष्कम्भश्चैव सम्प्रोक्तास्तथा चैवापराजितः विष्कम्भापस्यतश्चैव मत्ता क्रीडस्तथैव च स्वस्तिको रेचितश्चैव पार्श्वस्वस्तिक एव च वृश्चिकश्चैव सम्प्रोक्तो भ्रमरश्च तथा परः मत्तस्खलितकश्चैव मदाद्विलसितस्तथा गतिमण्डलको ज्ञेयः परिच्छिन्नस्तथैव च परिवृत्तो रेचितः स्यात् तथा वैशाखरेचितः परावृत्तोऽथ विज्ञेयस्तथा चैवाप्यलातकः पार्श्वश्चेतोऽथ सम्प्रोक्तो विद्युत्भ्रान्तस्तथैव च ऊरुद्वृत्तस्तथा चैव स्यादालीधस्तथैव च रेचितश्चापि विज्ञेयः
तथैवाच्छुरितः पुनः आक्षिप्तरेचितश्चैव सम्भ्रान्तश्च तथा परः अपसर्पस्तु विज्ञेयस्तथा चार्थनिकुट्टकः द्वात्रिंशदेते सम्प्रोक्ता अङ्गहारास्तु नामतः एतेषां तु प्रपक्ष्यामि प्रयोगं करणाश्रयं हस्तपादप्रचारश्च यथा योज्यः प्रयोक्तृभिः अङ्गहारेषु वक्ष्यामि करणेषु च वैद्विजाः सर्वेषामङ्गहाराणां निष्पत्तिः करणैत्यतः तान्यतः सम्प्रवक्ष्यामि नामतः कर्मतस्तथा हस्तपादसमायोगो नृत्तस्य करणं भवेत् द्वे नृत्तकरणे चैव भवतो नृत्तमातृका द्वाभ्यां त्रिभिश्चतुर्भिर्वाप्यङ्गहारस्तु मातृभिः त्रिभिः कलापको ज्ञेयश्चतुर्भिर्मण्डकस्तथा पञ्चैव करणानि स्युः सङ्घातक इति स्मृतः षड्भिर्वा सप्तभिर्वापि अष्टभिर्नवभिस्तथा करणैरिह संयुक्ता अङ्गहाराः प्रकीर्तिताः एतेषामेव वक्ष्यामि हस्तपादविकल्पनं तलपुष्पपुटं पूर्वं वर्तितं वलितोरुकम् अपविद्धं समनखं लीनं स्वस्तिकरेचितं मण्डलस्वस्तिकं चैव निकुट्टकमथापि च तथैवार्थनिकुट्टं च कडिच्छिन्नं तथैव च अर्धरेचितकं चैव वक्षस्वस्तिकमेव च उन्मत्तं स्वस्तिकं चैव पृष्ठस्वस्तिकमेव च दिक्स्वस्तिकमलातं च तथैव च कटीसमम् आक्षिप्तरेचितं चैव विक्षिप्ताक्षिप्तकं तथा अर्धस्वस्तिकमुद्दिष्टम् अञ्जितं च तथा परम् भुजङ्गत्रासितं प्रोक्तम् ऊर्ध्वजानु तथैव च निकुञ्जितं च मत्तल्लि त्वर्थमत्तल्लि चैव हि स्याद्रेचितनिकुट्टं च तथा पादापविद्धकम् वलितं खूर्णितं चैव लिलितं च तथा परम् दण्डपक्षं तथा चैव भुजङ्गत्रस्तरेचितं नूपुरं चैव सम्प्रोक्तं तथा वैशाखरेचितं भ्रमरं चतुरं चैव भुजङ्गाञ्चितमेव च दण्डरेचितकं चैव तथा वृश्चिककुट्टितं कडिभ्रान्तं तथा चैव लतावृश्चिकमेव च छिन्नं च करणं प्रोक्तं तथा वृश्चिकरेचितं वृश्चिकं विंसितं चैव तथा पार्श्वनिकुट्टकं ललाटतिलकं क्रान्तं कुञ्चितं चक्रमण्डलम् उरोमण्डलमाक्षिप्तं तथा तलविलासितम् अर्गणं चाथ विक्षिप्तम् आवर्तं दोलपादकं विवृत्तं विनिवृत्तं च पार्श्वक्रान्तं निसुम्भितं विद्युद्भ्रान्तमतिक्रान्तं विवर्तितकमेव च गजक्रीडितकं चैव तलसंस्फोटितं तथा गरुडप्लुतकं चैव गण्डसूजितथा परं परिवृत्तं समुद्दिष्टं पार्श्वजानुत्तथैव च गृध्रावलीनकं चैव सन्नतं सूच्यथापि च अर्धसूचीति करणं सूचीविद्धं तथैव च अपकान्तं च सम्प्रोक्तं मयूरलिलितं तथा सर्पितं दण्डपादं च हरिणप्लुतमेव च प्रेङ्खोलितं नितम्बं च स्खलितं करिहस्तकं प्रसर्पितं समुद्दिष्टं सिंहविक्रीडितं तथा सिंहाकर्षितमुद्वृत्तं तथोपसृतमेव च तलसङ्घट्टितं चैव जनितं चावहित्थकं निवेशमेलात् एलकाक्रीडम् ऊरूद्वृत्तं तथैव च मदस्खलितकं चैव विष्णुक्रान्तमथापि च सम्भ्रान्तमथ विष्कम्भम् उल्खट्टितमथापि च
वृषभक्रीडितं चैव लोलितं च तथा परम् नागापसर्पितं चैव शकटाख्यं तथैव च गङ्गावतरणं चैवेत्युत्तमष्टाधिकं शतम् अष्टोत्तरशतं ह्येतत् करणानां मयोदितं नृत्ये युद्धे नियुद्धे च तथा गतिपरिक्रमे गतिप्रचारे वक्ष्यामि युद्धचारी विकल्पनम् तथापि संयोज्यम् आचार्येर्नाट्यशक्तितः प्रायेण करणे कार्यो वामो वक्षस्थितः करः चरणस्यानुगश्चापि दक्षिणस्तु भवेत् करः हस्तपादप्रजारं तु कडिपार्श्वोरुसंयुतम् उरः पृष्ठोदरोपेतं वक्ष्यमाणं निबोधत यानि स्थानानि याश्चार्यो नृत्तहस्तास्तथैव च सामात्रकेति विज्ञेया तद्योगात् करणं भवेत् वामे पुष्पपुटः पार्श्वे पादोऽग्रतलसञ्जरः तथा च सन्नतं पार्श्वं तलपुष्पपुटं भवेत् कुञ्चितौ मणिबन्धे तु व्यावृत्तपरिवर्तितौ हस्तौ निपतितौ चूर्वोर्वर्तितं करणं तु तत् शुकतुण्डौ यथा हस्तौ व्यावृत्तपरिवर्तितौ ऊरो च वलितौ यस्मिन् वलितोरुत्तदुच्यते आवर्त्य शुकतुण्डाख्यम् ऊरुपृष्ठे निपातयेत् वामहस्तं तथा वक्षस्यपवित्थं तु यद्भवेत् श्लिष्टौ समनखौ पादौ करौ चाभिप्रलम्बितौ देहस्वाभाविको यत्र भवेत् समनखं तु तत् पताकाञ्जलिवक्षस्थं प्रसारितशिरोधरं निकुञ्चितां सकूडं च तल्लीनं करणं स्मृतं स्वस्तिकौ रेचिताविद्धौ विश्लिष्टौ कटिसंस्थितौ यत्र तत्करणं ज्ञेयं बुधैः स्वस्तिकरेचितम् स्वस्तिकौ तु करौ कृत्वा प्राङ्मुखोर्ध्वतलौ समौ तथा च मण्डलं स्थानं मण्डलस्वस्तिकं तु तत् निकुट्टितौ यदा हस्तौ स्वबाहुशिरसोन्दरे पादौ निकुट्टितौ चैव ज्ञेयं तत्तु निकुट्टकम् कुञ्जितो बाहुशिरसि हस्तस्वभिमुखाङ्गुलिः निकुञ्जितश्च पादः स्यात् भवेदर्थनिकुट्टकम् पर्यायशः कटिश्चिन्ना बाहो शिरसि पल्लवौ पुनः पुनश्च करणं कटिच्छिन्नं तु तद्भवेत् अभविद्धः करः सूच्या पादश्चैव निकुट्टितः सन्नतं यत्र पार्श्वं च तद्भवेदर्थरेचितम् स्वस्तिकौ चरणौ यत्र करौ वक्षसि रेचितौ निकुञ्चितं तथा वक्षौ वक्षस्वस्तिकमेव तत् अञ्जितेन तु पादेन रेचितौ तु करौ यदा उन्मत्तं करणं तत्तु विज्ञेयं नाट्यकोविदैः हस्ताभ्यामथ पादाभ्यां भवतः स्वस्तिकौ यदा तत्स्वस्तिकमिति प्रोक्तं करणं करणार्थिभिः विक्षिप्ताक्षिप्तबाहुभ्यां स्वस्तिकौ चरणौ यदा अवक्रान्तार्थसूजिभ्यां तत्पृष्ठस्वस्तिकं भवेत् पार्श्वयोरग्रदश्चैव यत्र श्लिष्टकृतो भवेत् स्वस्तिको हस्तपादाभ्यां तद्दिक्स्वस्तिकमुच्यते अलातं चरणं कृत्वा व्यंसयेत् दक्षिणं करम् ऊर्ध्वजानुक्रमं कुर्यादलातकमिति स्मृतम् स्वस्तिकापसृतः पादः करौ नाभिकटे स्थितौ पार्श्वमुद्वाहितं चैव करणं तत्कटे समम् हस्तो हृदि भवेद्वामः सव्यश्चाक्षिप्तरेचितः रेचितश्चापविद्धश्च तत्स्यादाक्षिप्तरेचितम् विक्षिप्तं हस्तपादं च तस्यैवाक्षेपणं पुनः यत्र तत्करणं ज्ञेयं विक्षिप्ताक्षिप्तकं द्विजाः स्वस्तिकौ चरणौ कृत्वा करिहस्तं च दक्षिणं
वक्षस्थाने तथा वामम् अर्धस्वस्तिकमादिशेत् व्यावृत्तपरिवृत्तस्तु स एव तु करो यदा अञ्जितो नासिकाग्रे तु तदञ्जितमुदाहृतम् कुञ्जितं पादमुत्क्षिप्य त्र्यश्वमूरुं विवर्तयेत् कटिजानविवर्तश्च भुजङ्गत्रासितं भवेत् कुञ्जितं पादमुत्क्षिप्य जानुस्तरसमं न्यसेत् प्रयोगवशगौ हस्तावूर्ध्वजानुप्रकीर्तितम् वृश्चिकं चरणं कृत्वा करं पार्श्वे निकुञ्जयेत् नासाग्रे दक्षिणं चैव ज्ञेयं तत्तु निकुञ्जितम् वामदक्षिणपादाभ्यां घूर्णमानोपसर्पणैः उद्वेष्टितापविद्धैश्च हस्तैर्मत्तल्युदाहृतम् स्खलितापसृतौ पादौ वामहस्तश्च रेचितः सव्यहस्तः कटिस्थः स्यात् अर्धमत्तल्लितत्स्मृतम् रेचितो दक्षिणो हस्तः पादः सव्यो निकुट्टितः दोळा चैव भवेद्वामस्तद्रेजितनिकुट्टितम् कार्यौ नाभितटे हस्तौ प्राङ्मुखौ कडकामुखौ सूजीविद्धावपक्रान्तौ पादौ पादापविद्धके अभविद्धो भवेद्धस्तः सूजीपादस्तथैव च तथा त्रीकं विवृत्तं च वलितं नाम तद्भवेत् वर्तिता घूर्णितः सव्यो हस्तो वामश्च दोलितः स्वस्तिकापसृतः पादः करणं घूर्णितं तु तत् करिहस्तो भवेद्वामो दक्षिणश्चापवर्तितः बहुशः कुट्टितः पादो ज्ञेयं तल्ललितं बुधैः ऊर्ध्वजानुविधायाथ तस्योपरि लतां न्यसेत् दण्डपक्षं तु तत्प्रोक्तं करणं नृत्तवेदिभिः भुजङ्गत्रासितं कृत्वा यत्रोभावविरेचितौ वामपार्श्वस्थितौ हस्तौ भुजङ्गत्रस्तरेचितं त्रिकं सुवलितं कृत्वा लतारेचितकौ करौ नूपुरं च तथा पादं करणे नूपुरे न्यसेत् रेचितौ हस्तपादौ च कटिग्रीवा च रेचिता वैशाखस्थानकेनैतत् भवेद्वैशाखरेचितम् आक्षिप्तस्वस्तिकः पादः करौ चोद्वेष्टितौ तथा त्रिकस्य वलनं चैव ज्ञेयं भ्रमरकं तु तत् अञ्जितस्याप्करो वामः सव्यश्चतुर एव तु दक्षिणः कुट्टितः पादश्चतुरं तत्प्रकीर्तितम् भुजङ्गत्रासितः पादो दक्षिणो रेचितः करः लदाख्यश्चकरो वामो भुजङ्गाञ्जितकं भवेत् विक्षिप्तं हस्तपादं तु समन्दाद्यत्र दण्डवत् रेच्यते तत्थिकरणं ज्ञेयं दण्डकरेचितम् वृश्चिकं चरणं कृत्वा द्वावप्यथ निकुट्टितौ विधातव्यौ करौ तत्तु ज्ञेयं वृश्चिककुट्टितं सूचीं तत् दत्त्वापविद्धं च दक्षिणं चरणं न्यसेत् रेजिता च कटित्यत्र कटिभ्रान्तं तदुच्यते अञ्जितः पृष्ठतः पादः कुञ्जितोऽर्थोत्तलाङ्गुलिः लदाख्यस्तु करो वामस्तल्लता वृश्चिकं भवेत् अलपद्मः कटे देशे छिन्नापद्या यशः कटे वैशाखस्थानकेनेह तच्छिन्नं करणं भवेत् वृश्चिकं चरणं कृत्वा स्वस्तिकौ च करावुभौ रेजितौ विप्रकीर्णौ च करौ वृश्चिकरेजितम् बाहुशीर्षाञ्चितौ हस्तौ पादः पृष्ठाञ्चितस्तथा दूरसन्नतपृष्ठं च वृश्चिकं तत्प्रकीर्तितम् आलीढं स्थानकं यत्र करौ वक्षसि रेजितौ ऊर्ध्वाधो विप्रकीर्णौ च व्यंसितं करणं तु तत् हस्तौ तु स्वस्तिकौ पार्श्वे तथा पादौ निकुट्टितः यत्र तत्करणं ज्ञेयं बुधै पार्श्वत् निकुट्टितं वृश्चिकं चरणं कृत्वा पादस्याङ्गुष्टकेन तु ललाडे तिलकं कुर्यात् ललाडतिलकं तु तत् पृष्ठतः कुञ्जितं कुर्यात् अतिक्रान्तक्रमं ततः
आक्षिप्तौ च करौ कार्यौ क्रान्तके करणे द्विजाः आद्यः पादो नतः कार्यः सव्यहस्ताश्च कुञ्चितः उत्तानो वामपार्श्वस्तत्कुञ्चितमुदाहृतम् प्रलम्बिताभ्यां बाहुभ्यां यद्गात्रेणानतेन च अभ्यन्तरापविद्धं स्यात् तज्ज्ञेयं चक्रमण्डलम् स्वस्तिकापसृतौ पादावपविद्धक्रमौ यदा उरोमण्डलिनौ हस्ता उरोमण्डलकं तु तत् आक्षिप्तं हस्तपादं च क्रियते यत्र वेगतः आक्षिप्तं नामकरणं विज्ञेयं तद्विजोत्तमाः ऊर्ध्वाङ्गुलितलः पादः पार्श्वेनोर्ध्वप्रसारितः प्रकुर्यादञ्जिततलौ हस्तौ तलविलासिते पृष्ठतः प्रसृतः पादो द्वौ ताळावर्धमेव च तस्यैव चानुगो हस्तः पुरदस्त्वर्गलं तु तत् विक्षिप्तं हस्तपादं च पृष्ठतः पार्श्वतोऽपि वा एकमार्गगतं यत्र तदाक्षिप्तमुदाहृतम् प्रसार्य कुञ्चितं पादं पुनरावर्तयेद्रुतं प्रयोगवशगौ हस्तौ तदावर्तमुदाहृतम् कुञ्चितं पादमुत्क्षिप्य पार्श्वात् पार्श्वं तु दोलयेत् प्रयोगवशगौ हस्तौ दोलापादं तदुच्यते आक्षिप्तं हस्तपादं च त्रिगं चैव विवर्तितं रेजितौ च तथा हस्तौ विवृत्ते करणे द्विजाः सूजीविद्धं विधायाथ त्रिगं तु विनिवर्तयेत् करौ च रेजितौ कार्यौ विनिवृत्ते द्विजोत्तमाः पार्श्वक्रान्तक्रमं कृत्वा पुरस्तादथ पातयेत् प्रयोगवशगौ हस्तौ पार्श्वक्रान्तं तदुच्यते पृष्ठतः कुञ्चितः पादो वक्षश्चैव समुन्नतं तिलके च करस्थाप्य तन्निसुम्भितमुच्यते पृष्ठतो वलितं पादं शिरोघृष्टं प्रसारयेत् सर्वतो मण्डलाविद्धं विद्युद्भ्रान्तं तदुच्यते अतिक्रान्तक्रमं कृत्वा पुरस्तात् सम्प्रसारयेत् प्रयोगवशगौ हस्तावतिक्रान्ते प्रकीर्तितौ आक्षिप्तं हस्तपादं च त्रिगं चैव विवर्तितं द्वितीयो रेजितो हस्तो विवर्तितकमेव तत् कर्णेञ्जितः करो वामो लता हस्तश्च दक्षिणः दोलापादस्तथा चैव गजक्रीडितकं भवेत् द्रुतमुत्क्षिप्य चरणं पुरस्तादथ पातयेत् तलसंस्फोटितौ हस्तौ तलसंस्फोटिते मतौ पृष्ठप्रसारितौ पादौ कुञ्चितौ रेचितौ करौ समुन्नतमुरश्चैव गरुडप्लुतकं भवेत् सूजीपादो नतं पार्श्वम् एको वक्षस्थितः करः द्वितीयश्चाञ्चितो गण्डे गण्डसूजित्तदुच्यते ऊर्ध्वापवेष्टितौ हस्तौ सूजीपादोपवर्तितः परिवृत्तं त्रिकं चैव परिवृत्तं तदुच्यते एकः समस्थितः पादः ऊरुपृष्ठे स्थितो परः मुष्टिहस्तश्च वक्षस्थः पार्श्वजानुत्तदुच्यते पृष्ठप्रसारितः पादः किञ्चिदञ्चितजानुकः यत्र प्रसारितौ बाहु तत्स्याद् गृध्रावलीनकम् उत्प्लुत्य कार्यावग्रतः स्वस्तिकस्थितौ सन्नतौ च तथा हस्तौ सन्नतं तदुदाहृतम् अञ्जितं पादमुत्क्षिप्य कुर्यादग्रस्थितं भुवि प्रयोगवशगौ हस्तौ सा सूची परिकीर्तिता वामः पादः शिरोदेशे सूजीपादश्च दक्षिणः यत्र तत्करणं ज्ञेयम् अर्धसूचीति नामतः पादसूच्या यदा पादो द्वितीयस्तु प्रविध्यते कटिवक्षस्थितौ हस्तौ सूचीविद्धं तदुच्यते कृत्वोरुवलितं पादम्
अपक्रान्तं क्रमं नयेत् प्रयोगवशगौ हस्तावपक्रान्तं तदुच्यते वृश्चिकं चरणं कृत्वा रेचितौ च तथा करौ तथा त्रिकं विवृत्तं च मयूरललितं भवेत् अंजितापस्य तौ पादौ शिरश्च परिवाहितं रेचितौ च तथा हस्तौ तत्सर्पितमुदाहृतम् नूपुरं चरणं कृत्वा दण्डपादं प्रसारयेत् क्षिप्रावित्थकरं चैव दण्डपादं तदुच्यते अतिक्रान्तक्रमं कृत्वा समुत्प्लुत्य निपातयेत् जङ्घाञ्चिता परिक्षिप्ता तद्विद्याधरिणप्लुतम् दोलापादक्रमं कृत्वा समुत्प्लुत्य निपातयेत् परिवृत्तत्रिकं चैव तत्प्रेङ्खोलितमुच्यते भुजावूर्ध्वविनिष्क्रान्तौ हस्तौ चाभिमुखाङ्गुली बद्धचारी तथा चैव नितम्बे करणे भवेत् दोलापादक्रमं कृत्वा हस्तौ तदनुगावुभौ रेचितौ घूर्णितौ चापि स्खलितं करणं भवेत् एको वक्षस्थितो हस्तः प्रोद्वेष्टितत्तलोपरः अञ्चितश्चरणश्चैव प्रयोज्यः करिहस्तके एकस्तु रेजितो हस्तो लदाख्यास्तु तथा परः प्रसर्पिततलौ पादौ प्रसर्पितकमेव तत् अलातं च पुरः कृत्वा द्वितीयं च द्रुतक्रमं हस्तौ पादानुगौ चापि सिंहविक्रीडिते स्मृतौ पृष्ठप्रसारितः पादस्तथा हस्तौ निकुञ्चितौ पुनस्तथैव कर्तव्यो सिंहाकर्षितके द्विजाः आक्षिप्तहस्तमाक्षिप्त देहमाक्षिप्तपादगम् उद्वृत्तगात्रमित्येतत् उद्वृत्तं करणं स्मृतम् आक्षिप्तश्चरणश्चैको हस्तस्यैव वशानुगः आनतं च तथा गात्रं तच्चोपसृतकं भवेत् दोलापादक्रमं कृत्वा तलसङ्घट्टितौ करौ रेचयेच्च करं वामं तलसङ्घट्टिते सदा एको वक्षस्थितो हस्तो द्वितीयश्च प्रलम्बितः तलाग्रसंस्थितः पादो जनिते करणे भवेत् जनितं करणं कृत्वा हस्तौ चाभिमुखाङ्गुली शनिर्निपतितौ चैव ज्ञेयं तदवहित्थकम् करौ वक्षस्थितौ कार्या उरोनिर्भुग्नमेव च मण्डलस्थानकं चैव निवेशं करणं तु तत् तलसञ्जरपादाभ्याम् उत्प्लुत्य पतनं भवेत् सन्नतं वलितं गात्रम् एलकाक्रीडितं तु तत् करमावृत्तकरणम् ऊरुपृष्ठेञ्जितं न्यसेत् जङ्घाञ्चिता तथोद्वृत्ता ऊरुद्वृत्तं तु तत् भवेत् करौ प्रलम्बितौ कार्यौ शिरश्च परिवाहितं पादौ च वलिता विद्धौ मदस्खलितके द्विजाः पुरः प्रसारितः पादः कुञ्चितो गमनोन्मुखः करौ च रेचितौ यत्र विष्णुक्रान्तं तदुच्यते करमावर्तितं कृत्वा शूरुपृष्ठे निकुञ्जयेत् ऊरुश्चैव तथा विद्धः सम्भ्रान्तं करणं तु तत् अपविद्धः करः सूच्या पादश्चैव निकुट्टितः वक्षस्थश्च करो वामो विष्कम्भे करणे भवेत् पादावुद्घट्टितौ कार्यौ तलसङ्घट्टितौ करौ नतं च पार्श्वं कर्तव्यं बुधैरुद्घट्टिते सदा प्रयुज्यालातकं पूर्वं हस्तौ चापि रेचयेत् कुञ्चिता वञ्चितौ चैव वृषभक्रीडिते सदा रेचिता वञ्चितौ हस्तौ लोलितं वर्तितं शिरः उभयोः पार्श्वयोर्यत्र तल्लोलितमुदाहृतम्
स्खलितापसृतौ पादौ शिरश्च परिवाहितं रेचितौ च तथा हस्तौ स्यादां नागावसर्पिते निषण्णाङ्गस्तु चरणं प्रसार्य तलसञ्जरम् उत्खाडितमुरः कृत्वा शकडास्यं प्रयोजयेत् ऊर्ध्वाङ्गुलितलः पादस्त्रिपदाकावधूमुखौ हस्तौ शिरः सन्नतं च गङ्गावतरणं त्विति यानि स्थानानि याश्चार्यो व्यायामे गदितानि तु पादप्रचारस्त्वेषां तु करणानामयं भवेत् ये चाभिनृत्तहस्तास्तु गदिता नृत्तकर्मणि तेषां समासतो योगः करणेषु विभाव्यते प्रायेण करणे कार्यो वामो वक्षस्थितः करः चरणस्यानुगश्चापि दक्षिणस्तु भवेत् करः चार्यश्चैव तु याः प्रोक्ता नृत्तहस्तास्तथैव च सा मातृकेति विज्ञेया तद्भेदात् करणानि तु अष्टोत्तरशतं ह्येतत् करणानां मयोदितम् इति भरतमुनेः नाट्यशास्त्रे ताण्डवलक्षणं नाम्नि चतुर्थे अध्याये अष्टोत्तरशतकरणानि समाप्तानि। धन्यवादः।